सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं कमलनयनं योगिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं क्षीरोधन्मत्प्रदेशे रुदिमणिविलसत्सैकते मौक्तिगादा मालाक्लुप्तासनस्तस्वर्गमणिविभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरभ्रैरुपरिविरतैर्मुक्तवीरूढपरिजैः आनन्देन स्फुरेयाधरविनयजङ्गभारमुकुन्दः भोपालो यस्य नाभेयदसुलमिलश्चन्द्रसूर्योदनेत्रे कर्णावादाशिरोद्योर्मुखमभिधानो यस्य वास्तैकमप्तिः अन्तस्थं यस्य विश्वं सुरलखगोभाग्यगन्धर्वदैत्यैः चित्रमरम्यते गन्त्रिभुवनमवशं विष्णुमेशं नमामि शयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं वेदकौशेयवादं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्यो वेदं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं सगङ्गदग्रन्थकिरीटकुण्डलं सपीतवस्त्रं दरदीर्घेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं जगदादिभुजं छायायां पारिजातस्य हेमसिंहादनोदये आसीनमम्बुदश्यामपायदाक्षमलङ्कृतं चन्द्रायणं च दर्बाहुं श्रीवत्साङ्गितमो रुक्मिणी सत्यभामाभ्यां सहितं नमस्ते भूतकृद्भूतवृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा मुक्तानां परमागतिः अव्ययपुरुषस्साक्षी क्षेत्रज्ञोऽक्षरमेव प्रधानपुरुषेश्वरः श्रीमान् केशवपुरुषोत्तमः सर्वशर्वशिवस्तानुभूताग्निगम्यः प्रभुरेश्वरः स्वयंभो शम्भुरादित्यपुष्कराक्षो महास्वरः अनादिविघ्नोऽगाधाविधाता साधुरुत्तमः अप्रमेयो श्रीकेश पद्मनाभो वरप्रभुः विश्वमेधावस्वष्टस्वनिष्ठस्तविलोत्रुवः अग्नाख्यशाश्वतकृष्णो लोकाक्षप्रदत्तरः प्रभोगस्य जगुद्धापवित्रं मङ्गलं फलम् ईशानप्राणप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरे विक्रमे धन्मे मेधावी विक्रमकृतः अनुत्तमादुराधर्षकृतज्ञकृतिरात्मवान् सुरेशशरणं जन्मविश्वरेखात् प्रजाभवः अहस्संवत्सरो व्याधप्रत्ययः सर्वदर्शनः अदः सर्वेश्वर सिद्धसिद्धिः सर्वादिरक्षितः प्रजागतिर्वेगात् माधवयोगविनिस्मृतः वसुर्वसुमनः सत्यः समात्मा समिनः समः अभागपुण्डरीकाक्षो वृषकर्मः प्रजागतिः रुद्रो बहुशिरावभ्रविश्वयो निश्चितिश्रवाः अमृतशाश्वतस्तानुर्वरारोधो महानवाः सर्वगः सर्वविद्वानुर्विचक्षेणो जनान्तरः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षस्वनाध्यक्षो धर्माध्यक्षकृताग्रहः चतुरात्मा सभ्यो हस्ततन्त्रं षष्ठचतुर्भुजः राजस्कर्भोजनं भोक्तादहिष्कर्भ्यगतादिजः अनगोविदयो वेदा विश्वयो निपुनर्वधुः उपेन्द्रो वामनप्रां शिरमोगश्रुतिरोक्तितः अतीन्द्रः सर्गः सर्गो कृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः मानवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशो श्रीमानमेयात्मा महाविदृत महेश्वरो महे
भक्ता श्रीनिवासनांगने अनिरुद्धस्वर आनंदो गोविंदो गोविंदांपते हरे चंद्रमनोहर सुवर्णो भुजगोत्तमः हिरण्यनाम सुगमान् पद्मनाभ प्रजापतिः अमृत्य सर्वदृक्सिंह सन्दादा सन्दिवां शिरः अजोधर्मजनस्य साविशुरात्मा जुनारिः गुरुगुरुतमोधाम सत्यः सत्यपराक्रमः निमिषानिमिषस्वग्रीवाचस्पतिरतारथिः अग्रणे ग्रामणे श्रीमान् न्यायो नेता समीरः सहस्रमोर्धा विश्वात्मा सहस्राख्यताश्रमात् आवर्तनानि वृत्तात्मा सम्प्रदः सम्प्रबन्धनः असम्बद्धको वह्निरनिलो धरणीधरः सुप्रधान प्रसन्नात्मा विश्वसत् विश्वभुं विभुः सत्कर्ता सत्कृतः साधुर्यघर्णाराजनोदरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृत्यते सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धिदानः वृषाहि वृषभोविन्दर वृषभरमा वृषोदरः वर्धनो वर्धमानश्चरवित्तश्चरिदानः सुभयादुर्दनो वाग्मे महेन्द्र वसुलावसुः ऐकरूपा बृहद्रो पश्चिम विष्णुप्रकाशनः ओजस्तेजोऽन्यदिनः प्रकाशात्मा प्रणामनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृताक्षोद्भवो भानुश्चशबिन्दुः सुरेश्वरः औषधन्यगरस्य सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनानलः कामः कामकृतान्तः कामः कामप्रदप्रभुः युगादिगन्त्यकामत्तो नैकमाजो महाजनः अदृश्यो व्यक्तरूपश्च सहस्रनिरलङ्करिण इष्टो विशिष्टशिष्टस्तर्शिखण्डे नहुजामृगः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महेधरः अक्षरप्रचितप्राणप्राणो भासमानगः अपाकिनिरनिष्ठारमप्रवक्त्रप्रदित्तिनः स्कन्दस्कन्दधरो वरदो वायुवाहनः वासुदेवो बृहद्भानुराजदेवः पुरन्दरः अशोकस्तारनस्तारुशूरशूरञ्जनेश्वरः अनुगोलस्य दावर्तः पद्मे पद्मभिलेक्षणः पद्मनाभोरविन्दाख्यः पद्मगर्भशरीरभृतः महन्तिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हविः सर्वलक्षणलक्षण्यो लक्ष्मीनिवान्मितिञ्जयः इक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महेन्द्रो महाभागो वेगवानविदाजनः उद्भवाक्षोभो देव श्रीगर्भो परमेश्वरः नरङ्गालनङ्गत्ता विगत्ता गानो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदातृभः पाठ्यपरमस्पष्टः दुष्टपुष्टः शिवेक्षणः रामो विरामो विरजो भार्गो रेजो रजोमयः एतस्य मधुरनामेत्थो धर्मो धर्मविरुत्तमः वैकुण्ठपुरुष प्राण प्राण प्रणवप्रदः हिरण्यगर्भः शत्रुभ्यो व्याप्तो वायुरथोक्षजः वरसुरगणकः परमेष्ठैवनिग्रहः उग्रसंवत्सरो रक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तारं प्रमाणं बीजमव्ययो अर्थोरद्धो महाघोषो महाभोगो महाधनः अनिर्विण्णस्तविस्तो भोद्धर्मयोगो महामघः नक्षत्रनेभिर्नक्षत्रे क्षमः क्षामः समीहरः यज्ञविद्यो महे